हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः षष्ठं दिनम्। अत्र गीतामाहात्म्यश्लोकाः समाप्यन्ते। एते श्लोकाः यदा अत्र गीताशास्त्रमिदं पुण्यम् इत्यस्मात् आरभ्य सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः तावत्पर्यन्तम् अत्र गीतामाहात्म्यं भवति। अनन्तरम् अन्ये श्लोकाः ध्यानश्लोकाः एव भवन्ति। वस्तुतः तत्र सम्प्रदाये यदा यदा गीता पठनं भवति तदा सर्वदा ध्यानश्लोकानां पारायणं तथा गीतामाहात्म्यश्लोकानां च पारायणं क्रियते इति सम्प्रदायः। अस्तु, अधुना अत्र गीतामाहात्म्यस्य सारं पश्यामः चेत् सर्वत्र अपि किम् उच्यते? प्रथमश्लोके गीताशास्त्रमिदं पुण्यं, तत्र सारः कः? विष्णोः पदमवाप्नोति इति तत्र सारः। येन गीताशास्त्रम् अधीयते सः प्राप्नोति। पुनः द्वितीयश्लोकस्य सारः कः? पुनर्जन्म क्षम्यतां, पापानि पूर्वजन्मकृतानि च न सन्ति इति तत्र सारः। तृतीये श्लोके अपि किम् उच्यते? संसारमलनाशनं भवति इति तत्र उच्यते। पुनः चतुर्थश्लोके किम् उच्यते? एतद् एकमेव शास्त्रं पर्याप्तम्, अन्यैः शास्त्रैः किं प्रयोजनम् इति तत्र उच्यते। किमर्थम् एकमेव शास्त्रम्? अत्र मोक्षार्थम् एकमेव शास्त्रं पर्याप्तम् इति अर्थः। पुनः अग्रिमे श्लोके पुनर्जन्म न विद्यते इति उच्यते। पुनः सर्वोपनिषदो गावः, तत्र सर्वासाम् उपनिषदां सारः अस्मिन् शास्त्रे विद्यते। वस्तुतः पश्यामश्चेत् वाक्यान्तरेण अत्र अर्थः कः उच्यते इत्युक्ते वस्तुतः तत्र मोक्षसाध्यार्थम् इदं शास्त्रम् इति तत्र इदं शास्त्रं प्रवर्तते। तदेव अस्य शास्त्रस्य माहात्म्यम् इति अत्र अर्थः गम्यते। एतेन सह अन्यानि प्रयोजनानि, आनुषङ्गिकप्रयोजनानि अपि भवन्ति। सुखजीवनं, सत्त्वशुद्धिः, एतत् सर्वं भवति। तत्सर्वम् आनुषङ्गिकं भवति। वस्तुतः अत्र शास्त्रस्य मुख्यं लक्ष्यं तु संसारात् विमोचनम् इत्येव तत्र शास्त्रस्य लक्ष्यं भवति। महान् च आत्मा च महात्मनः भावः माहात्म्यं, गीतायाः माहात्म्यं गीतामाहात्म्यं। समीचीनम्। तत्र गीताशास्त्रम् इत्येतत्तु मोक्षशास्त्रम् इति सर्वैः उच्यते। अत्र विषयः मोक्षः कः भवति, मोक्षसाधनार्थं किं करणीयम् इत्येव तत्र गीताशास्त्रे विषयः। अतः एव गीताशास्त्रं वस्तुतः सम्पूर्णशास्त्रम् इत्यपि उच्यते, वेदानां सारः इत्यपि उच्यते। पुनः गीतायाः भावेन तत्र महाभारतमपि पञ्चमवेदः इत्यपि उच्यते। अतः गीताशास्त्रं मोक्षशास्त्रम् इत्यपि उच्यते इति ज्ञातम् अस्माभिः। इदानीं किञ्चित् तत्र चिन्तनं कुर्मः। मोक्षशास्त्रं नाम मोक्षः एव तत्र विषयः भवति इति ज्ञातम्। इदानीं मोक्षः नाम विमोचनम् इति। इदानीं कस्य मोक्षः, कस्मात् मोक्षः इत्येतत् चिन्तनीयम्। अत्र बन्धनात् मोक्षः इत्येव भवति। अतः यस्य बन्धः, यः बद्धः अस्ति तस्य मोक्षः भवति इति अर्थः। इदानीं पुनः बन्धनं नाम कुत्र अस्माकम् अथवा कस्य अस्माकं बन्धनम् अस्ति पृच्छामः चेत् तत्र यथा अस्माभिः दृष्टं संसारबन्धनात् मोक्षः इति तत्र अर्थः गम्यते। संसारात् मोक्षः भवति अनेन शास्त्रेण इति ज्ञायते। इदानीं पुनः गीताशास्त्रं पश्यामश्चेत् महाभारतस्य अन्तर्भूतः कश्चन भागः इति ज्ञातं। तत्रापि कथां भवन्तः जानन्ति एव, तथापि अहं स्थूलरूपेण वदामि। यत्र पाण्डवकौरवाणां युद्धं भवति तदानीं युद्धप्रसङ्गे अर्जुनः सम्पूर्णं युद्धपरिसरं द्रष्टुम् इच्छति। तदानीं दृष्ट्वा अर्जुने तत्र दुःखं भवति। तत् परिहाराय कृष्णं पृच्छति अर्जुनः। तदानीं गीताोपदेशः आरब्धः इत्येतत् वयं जानीमः। तत्र पुनः कृष्णार्जुनसंवादः
केन उच्यते इति पृच्छामः चेत् तत्र सञ्जयेन गीता संवादः उच्यते। कम् उच्यते, कः उच्यते? अत्र धृतराष्ट्रः एव सञ्जयेन उच्यते इति ज्ञातम्। धृतराष्ट्रेण निराकृते सञ्जयः दिव्यचक्षुः प्राप्नोति। तेन सञ्जयः सम्पूर्णं युद्धपरिसरं द्रष्टुं शक्नोति। अत्र पुनः अत्र दिव्यचक्षुषः विषयः कश्चन वर्तते। तेन चक्षुषा न केवलं तत्र प्रवर्तमानं ज्ञायते, तत्र विद्यमानानां प्रत्येकं जनानां मनसि प्रवर्तमानं चिन्तनमपि ज्ञायते इति तत्र विशेषः। अत्र महाभारते एव उच्यते, मनसा चिन्तितमपि वेत्स्यति सञ्जयः इति उच्यते। अत्र युद्धपरिवारे येन केनापि यत्किमपि चिन्त्यते तदपि सञ्जयः ज्ञास्यति इति तत्र अर्थः। अत्र तादृशं दिव्यचक्षुः सञ्जयः प्राप्नोति। अत्र सञ्जयः धृतराष्ट्रस्य सारथिः अस्ति। यथा अर्जुनस्य सारथिः कृष्णः, तथा धृतराष्ट्रस्य सारथिः सञ्जयः अस्ति। अत्र वस्तुतः पश्यामः चेत् गीताश्लोकान् वयं पश्यामश्चेत्, इदानीं धर्मक्षेत्रे कुरुक्षेत्रे इत्येवं पश्यामश्चेत्, वस्तुतः गीताशास्त्रं कृष्णेन प्रोक्तम्, अर्जुनेन श्रुतं, तत्तु व्यासेन उक्तं, तद् अग्रे गणेशेन लिखितम् इति भवति। यदा कृष्णः अर्जुनं प्रति गीता उपदेशं कृतवान्, तदानीं श्लोकरूपेण प्रायशः न कृतवान् न स्यात्, यतः संवादरूपेण अपि अभविष्यत् सः उपदेशः। परन्तु अत्र व्यासेन अत्र श्लोकरूपेण यत् अयं संवादः विरचितः प्रथमम्। अतः साक्षात् कृष्णः एव श्लोकरूपेण उक्तवान् इति वक्तुं न शक्नुमः, न जानीमः वस्तुतः। अतः व्यासः एव श्लोकरचनां कृतवान् इति ज्ञायते। पुनः कृष्णः अध्यायशः उपदेशं न कृतवान्। अयं प्रथमः अध्यायः, अयं द्वितीयः अध्यायः, एतत् शृणोतु अर्जुन, तथा न उक्तवान्। सः प्रायशः संवादरूपेण तत्र उपदेशः जातः इति मन्यते। पुनः अग्रे व्यासेन एव श्लोकरूपेण विरचितं, तथा अध्यायशः च विभागः अपि व्यासेन एव कृतः। पुनः अग्रे अध्यायनामानि तु व्यासेन न कृतानि, यथा अर्जुनविषादयोगः, साङ्ख्ययोगः, एतानि नामानि यानि सन्ति, तानि नामानि तु अग्रे आगतैः आचार्यैः तत्र विद्यमानं विषयं दृष्ट्वा अध्यायनाम दत्तम्। Thank you all for watching this video online. If you want to join these live sessions and if you meet the prerequisites of this course, you can register using the link given in the description. If you have any queries or if you have any comments, you can drop in the comment section below. If you like this, please share this with your friends and others, and let us meet in the next session. Dhanyawadaha.